सऊदी अरब देशः सूडान देशे बद्धानां भारतीय नागरिकानां सहायतार्थम् अग्रे आगतः। सऊदी अरब देशः स्वनागरिकान् राजनीतिपटून् च समेत्य भारत सहितानां अन्येषां देशानां सार्धैकशततः अधिकान् नागरिकान् सूडान देशात् निष्कासितवान्। तावत् सूडान देशे बद्धानां भारतीयानां निष्कासनाय भारतस्य प्रयत्नाः इतोपि जायमानाः। विदेश मंत्री डॉक्टर एस जयशंकर गुयाना देशस्य राष्ट्रपतिम इरफान अली इत्येतम अथ च उपराष्ट्रपतिम भरत जगदेव इत्येतम सम्मिलितवान। पंचमस्य भारत गुयाना संयुक्त समित्याः उपवेशनस्य सहाध्यक्षताम् अपि कृतवान्। अस्मिन् सत्रे कृषि रक्षा सहकार्यम आधारभूत संरचना विकासः इत्यादयः विषयाः चर्चापथं गताः। केन्द्रीय गृहमंत्री अमित शाह अद्य तेलंगाना राज्ये सांसद प्रवास योजनांतर्गतां जनसभां संबोधयिष्यति। अचिरादेव ऑस्कर पुरस्कार विजेतुः चलचित्रस्य आरआरआर इत्यस्य दलीय सदस्यैः सह अपि तदीय मेलन कार्यक्रमः। भारतस्य G20 इत्येतस्य अध्यक्षतायां भुवनेश्वर नगरे शिक्षा कार्य समूहस्य तृतीय सभायाः पूर्वं भुवनेश्वरे कार्यस्य भविष्यम् इति विषये विशेष प्रदर्शनी आयोजिता भविष्यति। केन्द्रीय शिक्षा मंत्री धर्मेन्द्र प्रधानः प्रदर्शन्याः उद्घाटनं करिष्यति। वाणिज्य उद्योग मंत्री पीयूष गोयल आशां प्रकटितवान् यत् अंतरराष्ट्रीय व्यापार शीघ्रमेव रूप्यकेषु भविष्यति। भारतीय रिजर्व बैंक इत्येतद् 18 देशानां स्व वित्तीय कोषैः सह विशेष रूप्यक संवित्तानां वोस्ट्रो इति लेखानां उद्घाटनस्य अनुमोदनं कृतवत्। राजकोट नगरे अवदत् सः यत् यूरोपीय संघ ब्रिटेन कनाडा देशैः सह व्यापार सहमति वार्ता अग्रिमपदे अस्ति। अद्य आईपीएल क्रीडायाः प्रथमे संघट्टे रॉयल चैलेंजर्स बैंगलोर राजस्थान रॉयल्स इत्येते दले सम्मुखे भविष्यतः। द्वितीये संघट्टे कोलकाता नाइट राइडर्स चेन्नई सुपर किंग्स इत्येतयोः दलयोः मध्ये स्पर्धा भविष्यति। यः क्रीडते एकस्मिन् रोमांचके संघट्टे पंजाब किंग्स इत्येतेन दलेन मुंबई इंडियंस इत्येतत् दलं 13 धावनांकैः पराजितम्। अभिवादय अहमस्मि हेमलता त्रिभवतां स्वागतम् एतस्मिन् डीडी न्यूज वार्ता प्रसारणे अथ वार्ताः विस्तरेण। सूडान देशे बद्धानां भारतीय नागरिकानां सहायार्थं सऊदी अरब देशः अग्रे आगतः। तेन स्वनागरिकान् राजनीतिपटून् च समेत्य भारत सहितानां अन्य देशानां सार्धैकशततः अधिक जनाः निष्कासिताः। सऊदी विदेश मन्त्रालयेन विज्ञप्तिः प्रकाशिता यत् सूडान देशात् स्वमित्र देशानां केचन नागरिकाः निष्कासिताः। वक्तव्यस्य अनुसारं सऊदी अरब देशस्य 91 नागरिकाः मित्रदेशानां 66 नागरिकाः च सुरक्षित रूपेण निष्कासिताः सन्ति। एतेषु भारतस्य पाकिस्तानस्य बांग्लादेशस्य बुल्गारिया देशस्य कुवैतस्य कतारस्य यूएई इत्येतस्य देशस्य इजिप्ट इत्येतस्य ट्यूनीशिया देशस्य फिलिपिन्स देशस्य कनाडा देशस्य बुर्किना फासो देशस्य च नागरिकाः सन्ति। तेषां सर्वेषां कृते सऊदी अरब देशः आवश्यकं सौविध्यं प्रददाति। सूडान देशे हिंसा प्रवृत्तेः अनन्तरं वैदेशिकानां प्रथमं आधिकारिकं निष्कासनम् इति एतत् ज्ञायते। बद्धानां भारतीयानां निष्कासनार्थं विदेशमंत्री डॉक्टर जयशंकरः सऊदी अरब सूडान देशाभ्यां सह निरन्तरं सम्पर्के आसीत्। विदेश मंत्री डॉक्टर एस जयशंकरः गुयाना देशस्य राष्ट्रपतिम इरफान अली इत्येतम अथ च उपराष्ट्रपतिम भरत जगदेव इत्येतम सह मिलित्वा प्रधानमन्त्रिणः नरेन्द्र मोदिनः सन्देशं तेभ्यः प्रसारितवान्। सः स्वस्य गुयाना देशस्य समकक्षेन ह्यू टोड इत्येतेन सह पंचमस्य भारत गुयाना संयुक्त समित्याः उपवेशनस्य सहायाध्यक्षताम् अपि कृतवान्।
पञ्चमस्य भारत गुयाना संयुक्त समित्याः उपवेशनस्य सहाध्यक्षताम् अपि कृतवान्। अस्मिन् सत्रे कृषिः, रक्षा सहकार्यम्, आधारभूत संरचना विकासः इत्येतादयः विषयाः चर्चापथं गताः। जयशंकरः स्वट्वीट माध्यमेन अवदत् यत् राष्ट्रपतिम् इरफान अली इत्येतम् अथ च उपराष्ट्रपतिम् भरत जगदेव इत्येतम् सह मिलित्वा आनन्दः अभवत्। अन्यस्मिन् ट्वीट संदेशे सः लिखितवान् यत् कृषिः, व्यापार निवेशः, स्वास्थ्यम्, औषधम्, नवीकरण ऊर्जा, रक्षा, नवीनता, प्रौद्योगिकी, पर्यटनम्, विकास सहभागिता इत्येतेषु विषयेषु सः चर्चां कृतवान्। गुयाना देशस्य भ्रमणानन्तरं विदेशमंत्री डॉक्टर जयशंकरः परश्वः प्रपरश्वः च पनामा देशस्य भ्रमणं करिष्यति। केन्द्रीय गृहमंत्री अमित शाह अद्य तेलंगानायां स्थिते चिविल्लायां विजय संकल्प सभां संबोधयिष्यति। तस्य यात्रा सांसद प्रवास योजना कार्यक्रमस्य अंशः अस्ति। अस्मिन् क्रमे सः नाटू नाटू इति गीताय प्रतिष्ठित ऑस्कर पुरस्कार विजेतृभिः सह मेलनं करिष्यति। अस्मिन् क्रमे सः निर्देशकं एस.एस. राजमौलिं, लेखकं के.वी. विजयेन्द्र प्रसादं, संगीतकारः एम.एम. कीरवानीं समेत्य चलचित्रस्य अभियन्तारौ जूनियर एन.टी.आर. रामचरणौ सम्मानयिष्यति। वाणिज्योद्योग मंत्री पीयूष गोयलः शनिवासरे आशां प्रकटितवान् यत् व्यापारिणः शीघ्रमेव विदेशीय व्यापारस्य निवारणं रूप्यकेषु कर्तुं शक्नुवन्ति। सः अवदत् यत् विभिन्न देशेभ्यः बहवः वित्तीय कोषाः भारतीय कोषेषु विशेषाः वोस्ट्रो इति लेखाः उद्घाटयन्ति। कार्पास मूल्यश्रृंखला परिकल्पनानां समीक्षायै गुजरातस्य राजकोट नगरे आयोजितस्य वस्त्र परामर्शदात्री समूहेन सह षष्ठ संवाद परस्य उपवेशनस्य अनन्तरं शनिवासरे आयोजिते पत्रकार सम्मेलने पीयूष गोयलेन एतत् उक्तम्। पीयूष गोयलः अवदत् यत् वयं शीघ्रमेव अनेकैः देशैः सह रूप्यकैः सह एव साक्षात् अन्ताराष्ट्रिय व्यापारं द्रक्ष्यामः। सः अवदत् यत् भारतस्य रिजर्व बैंक इत्येतत् यूके, सिंगापुर, न्यूजीलैंड इत्यादिषु 18 देशेषु स्वस्व वित्तीय कोषैः सह विशेष रूप्यक समन्विताः वस्त्रो इति लेखाः उद्घाटयितुं षष्टि संख्याकान् अनुरोधान् अनुमोदितवत् अस्ति। वाणिज्य मंत्री अवदत् यत् केन्द्रीय वित्तकोषः विभिन्नेषु देशेषु स्वसमकक्षैः सह एतस्मिन् विषये चर्चां कुर्वन् अस्ति। सः एतत् अपि अवदत् यत् यूरोपीय संघ यूके, कनाडा इत्याताभिः विकसित क्षेत्रैः सह मुक्त व्यापार सहमति सम्बद्धा वार्ता उन्नत चरणे अस्ति। वाणिज्य मंत्री उक्तवान् यत् सम्पूर्णं विश्वं भारतेन सह व्यापकं आर्थिक सहभागितायै सहमतिं कर्तुम् इच्छति। वस्त्रक्षेत्रस्य कृते उत्पादनसम्बद्धायाः प्रोत्साहन योजनायाः द्वितीयचरणस्य विषये सः अवदत् यत् अतीव शीघ्रमेव योजनायाः रूपरेखा अन्तिमरूपेण निर्धारिता भविष्यति। भारतस्य G20 इत्येतस्य अध्यक्षतायां भुवनेश्वरनगरे शिक्षा कार्यसमूहस्य तृतीय सभायाः पूर्वं भुवनेश्वरे कार्यस्य भविष्यम् इति विषये विशेष प्रदर्शनी आयोजिता भविष्यति। केन्द्रीय शिक्षा मंत्री धर्मेन्द्र प्रधान प्रदर्शन्याः उद्घाटनं करिष्यति। प्रदर्शनी विनिर्माणस्य, शासनस्य, शिक्षणस्य च भविष्यस्य सह समावेशी वृद्धेः विषये केन्द्री भविष्यति। कार्यस्य भविष्यस्य विषये कार्यशाला अपि अत्र आयोजिता भविष्यति। विद्यालय शिक्षा पाठ्यक्रमे कौशलस्य एकीकरणं, भविष्ये सज्जं कार्यबलं निर्मातुं च अत्र विशेष चर्चा भविष्यति। अस्मिन् सत्रे च मूलभूत साक्षरता प्रौद्योगिक्याः माध्यमेन शिक्षणे च समावेशिता गुणवत्तायुता च शिक्षा इत्यादीनां महत्वपूर्ण विषयाणां विषये वस्तुतः अत्र गहनतया चर्चा भविष्यति। एषु दिवसेषु कर्णाटकस्य निर्वाचन युद्धे राजनीतिगतः प्रत्येकमपि वर्णः दरीदृश्यमानः।
विविध दलीयाः नेतारः एकत्र तु स्वप्रतिज्ञा वचनोल्लेख पुरस्सरं जनसामान्यं प्रति गच्छन्ति, अपरत्र आरोप प्रत्यारोप क्रमः अपि प्रचलति। राज्ये महान्तः नेतारः जनसभा अनुष्ठानं कुर्वन्तः सन्ति, परं मध्ये मध्ये अनेकेषां नेतॄणां दलगता निष्ठा अपि परिवर्तमाना दृश्यमाना। कर्णाटके तावत् मे मासस्य दशमे दिनांके विधानसभा निर्वाचनार्थं मतदानं भविष्यति। मतगणना च मे मासिके त्रयोदशे दिनांके भविष्यति इत सर्वैः विदितमेव तथ्यम्। पूर्वोत्तर भारतीयानि राज्यानि अद्य विकासस्य मार्गे धावमानानि, अंकीय संपर्क दिशि अद्य विशेषगत्या प्रवर्धमानानि सन्ति। अरुणाचल प्रदेशस्य सुदूरस्थ सीमा ग्रामान् संयोक्तुं 4G मोबाइल टावर इत्येतस्य संस्थापन रूपः उपहारः प्रशासन पक्षतः प्राप्तः। एतद्द्वारा तादृशेभ्यः ग्रामेभ्यः 4G इति सेवा प्रदास्यते, ये अद्यावधि उत्तम संपर्कात् वञ्चिताः आसन्। अनेन सह अरुणाचल प्रदेशस्य 37,300 ग्रामाः अंकीय संपर्कस्य सुगमतां प्राप्नुयुः। केंद्रीय मंत्री पीयूष गोयलः गिर सोमनाथे आयोजिते तमिल संगमम प्रदर्शन्यांगणे भ्रमणं कृतवान्। अत्रावसरे सः उक्तवान् यत् सौराष्ट्र तमिल संगमम माध्यमेन द्वयोः प्रान्तयोः पुरातन संबंधान् योजयितुं प्रयासाः क्रियन्ते। ज्योति सुरेखा बेनमः तुर्की देशस्य अंतरालल्यां प्रचलिते धनुर्वेध विश्व चषक प्रतियोगितायाः प्रथम स्तरे उत्तमं प्रदर्शनं कुर्वती द्वौ स्वर्ण पदकौ विजितवती। ज्योतिः मिश्रिते एकले स्पर्धयोः स्वर्ण पदकं विजितवती। ज्योतिः सुरेखा ओजस प्रवीण देवतले इत्येतत् भारतीय युगलं ताइवान युगलं पञ्चाङ्कान अंतरालेन पराजितवत्। तत्रैव इतः परं ज्योतिः कोलंबियायाः सारा लोपेजं मिश्रितैकल स्पर्धाक्रमे अंतराल त्रयेन पराजित्य स्वर्ण पदकं विजितवती। सममेव ज्योतिः वर्षस्थान्ते मेक्सिको वर्षस्यान्ते मेक्सिको इत्यस्य हरमोसिलो इत्यत्र जायमानायां धनुर्वेध विश्व चषक प्रतियोगितायां क्रीडितुं योग्यत्वं अर्जितवती। अद्य IPL क्रीडायाः प्रथमे संघट्टे रॉयल चैलेंजर्स बैंगलोर राजस्थान रॉयल्स इत्येते दले सम्मुखे भविष्यतः। द्वितीये संघट्टे कोलकाता नाइट राइडर्स चेन्नई सुपर किंग्स इत्येतयोः दलयोः मध्ये स्पर्धा भविष्यति। तावत् ह्यः क्रीडिते एकस्मिन् रोमांचके संघट्टे पंजाब किंग्स इत्येतेन दलेन मुंबई इंडियंस इत्येतत् दलं 13 धावनांकैः पराजितम्। एतत् वार्ता संस्करणम् अधुना सम्पद्यते। अभिनव वार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।